हरिः ओम श्री गुरुभ्यो नमः. These shlokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. Sriman Narayaniyam Dashakam 32 Sloka 1. Pura Hayagriva Maha Asurena Pura Hayagriva Maha Asurena Shashta Antaranta Udyat Akanda Kalpe Shashta Antaranta Udyat Akanda Kalpe Shashtantarantodya Kanda Kalpe षष्टान्तरान्तोद्यत काण्डकल्पे पुरा हयग्रीव महासुरेण षष्टान्तरान्तोद्यत काण्डकल्पे पुरा हयग्रीव महासुरेण षष्टान्तरान्तोद्यत काण्डकल्पे निद्रा उन्मुख ब्रह्ममुखात् निद्रा उन्मुख ब्रह्ममुखात् निद्रोन्मुख ब्रह्ममुखात् निद्रोन्मुख ब्रह्ममुखात् हृतेषु वेदेषु अधित्सः किल मत्स्यरूपम् वेदेषु अधित्सः किल मत्स्यरूपम् वेदेष्वधित्सः किल मत्स्यरूपम् वेदेष्वधित्सः किल मत्स्यरूपम् निद्रोन्मुख ब्रह्ममुखात् हृतेषु वेदेष्वधित्सः किल मत्स्यरूपम् निद्रोन्मुख ब्रह्ममुखात् हृतेषु वेदेष्वधित्सः किल मत्स्यरूपम् पुरा हयग्रीव महासुरेण षष्टान्तरान्तोद्यत काण्डकल्पे निद्रोन्मुख ब्रह्ममुखात् हृतेषु वेदेष्वधित्सः किल मत्स्यरूपम् पुरा हयग्रीव महासुरेण षष्टान्तरोन्तोद्यत काण्डकल्पे निद्रोन्मुख ब्रह्ममुखात् हृतेषु वेदेष्वधित्सः किल मत्स्यरूपम् पुरा हयग्रीव महासुरेण षष्टान्तरान्तोद्यत काण्डकल्पे निद्रोन्मुख ब्रह्ममुखात् हृतेषु वेदेष्वधित्सः किल मत्स्यरूपम् पुरा हयग्रीव महासुरेण षष्टान्तरान्तोद्यत काण्डकल्पे निद्रोन्मुख ब्रह्ममुखात् हृतेषु वेदेष्वधित्सः किल मत्स्यरूपम्